श्री सिद्धविनायकस्तोत्रम्। ॐ अस्य श्री सिद्धविनायकस्तोत्रस्य इक्ष्वाकु ऋषिः अनुष्टुप् छन्दः। श्री सिद्धविनायको गणपतिर्देवता बं बीजम् हूं शक्तिः ममाभीष्टसिद्धये सिद्धविनायकस्तोत्रपठने विनियोगः। ध्यानम्। ॐ अनिशमदविघूर्णम् स्वर्णवर्णम् सुकर्णम् श्रुणिमणिवरपाशाभीत्यभीष्टम् दधानम् मनुजदनुजदेव्यै सेवनीयाङ्घ्रियुग्मम् विमलकमलमध्यासीनमीडे गणेशम्। ॐ गणपतये नमः। इक्ष्वाकुरुवाच नमस्कृत्य महादेवम् एकदन्तम् विनायकम् अभिषेके सदा तेन स्तुतः स्कन्देन यः पुरा यस्य स्मरणे पुण्यानि यशांसि ब्रह्मचारिणाम् कार्यार्थी साधयेत् पूर्वम् तन्नमामि विनायकम् महागणपतिम् शूरम् अजितम् जयवर्धनम् एकदन्तम् द्वितीयम् च चतुर्दन्तम् चतुर्भुजम् त्र्यक्षम् त्रिशूलहस्तम् च रक्तनेत्रम् वरप्रदम् आम्बिकेयम् शङ्कुकर्णम् प्रचण्डम् चण्डनायकम् आरक्तम् दण्डिनम् चैव बह्निवक्त्रम् हुतप्रियम् अनर्चितो विघ्नकरः सर्वकार्येषु यो नृणाम् तन्नमामि गणाध्यक्षम् भीममुग्रमुपासुतम् मदमत्तम् विरूपाक्षम् इह वक्त्रसमुद्भवम् सूर्यकोटिप्रतीकाशम् भिन्नाञ्जनचयोपमम् ध्रुवम् सुनिश्चलम् शान्तम् तन्नमामि गजाननम्। नमस्ते गजरूपाय गणानाम् पतये नमः। मेरुमन्दररूपाय नमः। कैलासवासिने विरूपाय सुरूपाय नमस्ते। ब्रह्मचारिणे भक्तप्रियाय देवाय नमः तुभ्यं विनायकम्। त्वया पुरा तु सर्वेषाम् देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिताः सर्वदानवाः। ऋषीणां देवतानां च नायकत्वं प्रकाशितम् यतः स्तुतः सुरैरग्रैः पूज्यसे त्वं भवात्मज। त्वामाराध्य गणाध्यक्षम् सर्वज्ञम् कामरूपिणम् कार्यार्थी रक्तकुसुमैः रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेज्जपन् त्रिकालमेककालम् वा नियतो नियताशनः। स्तोत्रेणानेन यः स्तोति नरो विन्दति वाञ्छितम् राजानं राजपुत्रं वा राजमन्त्रिणमेव वा राज्यं वा सर्वविघ्नेशम् वशं कुर्यात् सराष्ट्रकम् अविघ्नं सततं तस्य कुरु विघ्नविनायक। येन त्वं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं समवाप्नोति स्तुत्वा देवं विनायकम्। विषमन्न भवेत् तस्य न च गच्छेत् पराभवम् न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। यः पठेत् शृणुयाद्वापि षड्भिर्मासैर्वरम् लभेत् संवत्सरेण संसिद्धिम् लभते नात्र संशयः। इति श्री नृसिंहपुराणोक्तम् सिद्धविनायक